अस्तु मान्याः सर्वेषां स्वागतम् अस्याम् अमरकोशकक्षायां वयं सर्वे वर्तामहे। अद्यतनस्य सत्रस्य आरम्भः मङ्गलमुखेन क्रियते। यथा वयं जानीमः मङ्गलाचरणम् अस्माभिः दृष्टमेव अस्ति, तस्य अभ्यासः अपि भवद्भिः कृतः स्यादेव। यस्य ज्ञानदया सिन्धोरगः यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। तस्मै अमृताय तस्मै अक्षयाय परमात्मने आत्मने वा नमस्काराः सन्ति। वयम् अद्यतनपाठे अग्रे सराः भवामः। अग्रे पठिष्यमाणस्य विषयस्य आरम्भात् पूर्वं समूहे केनचन महोदयेन प्रश्नः कृतः अस्ति। तस्य प्रश्नस्य अहं समाधानं वक्तुम् इच्छामि। कश्चन रजनीश डी महोदयः प्रश्नं कृतवान् अस्ति, नाम तत्र टेलिग्राम् मध्ये प्रश्नं कृतवान् अस्ति। चर्चा शङ्का समाधानं च इत्यत्र टापिक् मध्ये कदाचित् भवद्भिः तत् दृष्टं स्यात्। मया अधुना स्क्रीन् शेर् न कृतमस्ति, यदा करिष्यामि अहं प्रक्ष्यामि एकवारं, परन्तु भवन्तः सद्यः तदपि पश्यन्तु। तन्नाम टेलिग्राम् मध्ये महोदयः यां शङ्काम् उपस्थापितवान् अस्ति तस्याः शङ्कायाः अहं समाधानं वदिष्यामि। यद्यपि मया समूहे वक्तव्यमिति आसीत्, परन्तु तद् वक्तुं न शक्तः, नाम व्यस्तः आसम् इति कारणात्। अस्तु मन्यः, एकक्षणं। वर्ड् फैल् कुतः आगच्छेत्? किं भवन्तः वर्ड् फैल् पश्यन्तः सन्ति? कोऽपि वदेत्? दृश्यते, समीचीनम्। अस्तु, महोदयस्य प्रश्नः मङ्गलाचरणे आसीत्। अत्र सः पृच्छति, नमामि, अत्र अक्षयः इति पदं सः इति पदं विशिष्यते वा? सः इति पदेन विशिष्यते वा? अन्वयः सः अक्षयः धीराः, एवं खलु? एकवारम् अत्र अन्वयः कृतः खलु, सः धीराः। पुनः यस्य ज्ञानदया सिन्धो अगाधस्य अनघः सेव्यताम् अक्षयो धीराः। सः अगाधस्य ज्ञानदया सिन्धो यस्य अगाधस्य ज्ञानदया सिन्धोः अनघाः गुणाः वर्तन्ते सः अक्षयः धीराः। सत्यं सत्यम्। अहम् अत्र अन्वये अक्षयः इति पदं लेखितुं विस्मृतवान्, तस्य अन्तर्भावं करोमि। सः अक्षयः धीराः। तर्हि महोदयेन अग्रे तत्र उक्तं सः अक्षयधीराः सेव्यताम् इति साधु वा? स्पष्टीकरोतु। धन्यवादः। अस्तु अस्तु अस्तु, वस्तुतः महोदयेन प्रश्नः कृतः, परन्तु तत्र अहम् अत्र अक्षयः इति लेखितुं विस्मृतवान् आसं खलु? अत्रापि न लिखितवान्, अत्रापि न लिखितवान्। अस्तु, चिन्ता नास्ति। तर्हि तत्र सत्यं सः इत्यस्य एव तत्र अस्माभिः विशेष्यत्वेन स्वीकर्तुं शक्यते अक्षयः इति पदं। वस्तुतः इमानि विशेषणानि एव सन्ति। सः इत्यपि विशेषणम् अस्ति, अक्षयः इत्यपि विशेषणम् अस्ति, धीराः इत्यपि एकं विशेषणं वर्तते। पुनश्च सः कीदृशः? सः अगाधः अस्ति इत्यपि विशेषणमेव अस्ति तस्य, आत्मनः अथवा परमात्मनः। पुनः सः कीदृशः अस्ति? सः ज्ञानदया सिन्धुः अपि वर्तते। तर्हि महोदयस्य कृते अहं धन्यवादमपि वदामि। महोदयेन अत्र मम एकः दोषः अपि परिष्कृतः। दोषः तु न, परन्तु विस्मरणवशात् अथवा प्रमादवशात् अक्षयः इति पदं मया अन्वये न स्थापितः, तस्यापि अत्र अन्तर्भावः कृतः। समीचीनं रजनीश्वर्याय धन्यवादः। अपि च यदि तस्य प्रश्नः एषः अस्ति तर्हि एतदेव अस्ति, नाम अत्र अक्षयः सः परमात्मा एव, सः धीराः एव। कुतः? नास्ति क्षयः यस्य, अथवा अविद्यमानः क्षयः यस्य, सः अक्षयः। सः कः?
सः परमात्मा एव अस्ति, परमेश्वरः एव अस्ति आस्तिकानां मते। नास्तिकानां मते तु नाम यथा ये निरीश्वरवादिनः सन्ति ते आत्मरूपम् अथवा चेतना रूपम् एव एकं पदार्थविशेषं स्वीकुर्वन्ति। ततः उपरि नाम यूनिवर्सल् पवर् तथा किमपि नास्ति, कापि शक्तिः नास्ति, ईश्वरः नास्ति इति तेषां मतम् अस्ति। तर्हि ये केपि यथापि इच्छन्ति ते यथा सौकर्यम् अत्र अर्थस्य ग्रहणं कर्तुं प्रभवन्ति। समीचीनं। यदि अत्र रजनीश महोदयः स्यात् तर्हि तस्य प्रश्नस्य उत्तरं लब्धं स्यात्। यदि इतोपि संशयः महोदयस्य स्यात् अथवा मम कश्चन परिष्कारः अवशिष्टः अथवा लक्षितः भवद्भिः, भवन्तः अत्र वक्तुं शक्नुवन्ति मान्यः। अस्तु मान्यः, तर्हि अधुना वयम् अग्रे गच्छामः। एतद् वर्ड् फैल् भवन्तः यथा उक्तवन्तः एव भवन्तः पश्यन्तः सन्ति। तत्र द्वितीयः श्लोकः तु अस्माभिः पठितः एव। समाहृत्य अन्यतन्त्राणि संक्षिप्तैः प्रतिसंस्कृतैः सम्पूर्णमुच्यते वर्गैः नामलिङ्गानुशासनं। किञ्च विगतपाठे गतपाठे अस्माभिः तत्र लिङ्गज्ञानोपायः ग्रन्थकारेण यः कृतः तस्य कथम् अस्माभिः लिङ्गज्ञानस्य कथम् अत्र अस्माभिः उपायः अथवा कथं शब्दानां लिङ्गं ज्ञातव्यम् इत्येतस्मिन् विषये अस्माभिः केवलः एकः एव श्लोकः पठितः गतपाठे मान्यः। सः प्रायशः रूपभेदेन साहचर्याच्च कुत्रचित् स्त्रीपुंनपुंसकं ज्ञेयं तद्विशेषविधेः क्वचित् इति। यद्यपि विस्तरेण से व्याख्यानं गते पाठे कृतं, तथापि किञ्चित् स्मरणं कुर्मः, ततः अग्रे गच्छामः। नाम रूपभेदेन अपि तत्र स्त्री पुंनपुंसकं ज्ञेयं। रूपभेदः कथं नाम कस्यचित् अन्ते इ भवति, आ भवति, अह भवति, अं भवति, एतेषां काचित् प्रसिद्धिः अस्ति। इ यस्य अन्ते भवति नदी इति वदते स्त्रीलिङ्गे भवन्ति। लता आ यस्य अन्ते भवन्ति तेपि स्त्री आकारान्त स्त्रीलिङ्गे भवन्ति। अह इति आधिक्येन अकारान्त पुल्लिङ्गे श्रूयते। अम् इति नपुंसकलिङ्गे अकारान्त नपुंसकलिङ्गस्य अन्ते श्रूयते। परन्तु सार्वत्रिकः एषः सिद्धान्तः न, अतः एव किमुक्तं प्रायशः नाम अधिकतया अधिकरूपेण एवम्। अपि च क्वचित् साहचर्यादपि लिङ्गं ज्ञातव्यं, यथा अश्वयुगश्विनी। सम्यक्। अपि च तत्र क्वचित् विशेषविधानं कृतं भवति, यथा भेरी स्त्री नाम भेरी शब्दः स्त्रीलिङ्गे भवति। भेरी इत्यस्मिन् एव अर्थे अन्यः कश्चन शब्दः अस्ति दुन्दुभिः। सः यद्यपि यं पदार्थं भेरी शब्दः बोधयति अथवा भेरी शब्दे उच्चारिते यस्य पदार्थस्य बोधः भवति, दुन्दुभिशब्दे उच्चारिते अपि तस्य एव पदार्थस्य बोधः भवति। परन्तु लिङ्गभेदः अस्ति। भेरीशब्दः स्त्रीलिङ्गे अस्ति, दुन्दुभिशब्दः पुल्लिङ्गे अस्ति। अतः तत्र विशेषविधानं मया कृतम् अस्ति, ततः भवन्तः जानन्तु इति उक्तं वर्तते। सम्यक्। इदानीं लिङ्गज्ञानोपायक्रमे तत्र वयम् अग्रे गच्छामः। अपि च अस्माकं क्रमे एषः अमरकोशस्य तत्र तृतीयः पाठः अपि आरब्धः भवति मान्यः। इतः पूर्वम् अस्माकं पाठद्वयं जातं वर्तते, तृतीया एषा कक्षा वर्तते। तर्हि अत्र पश्यन्तु, अग्रे कं विषयं कथयति ग्रन्थकारः, सः विषयः भवद्भिः अवधानेन श्रोतव्यः। आदौ तु अग्रे यद्यपि अग्रिम 5 श्लोकान् यावत् अस्माभिः पारायणं कृतमासीत्, तथापि एकवारं पारायणं करोमि। पश्यन्तु। भेदाख्यानाय न द्वन्द्वो नैकशेषो न संकरः कृतोऽत्र भिन्नलिङ्गानामनुक्तानां क्रमादृते इत्येवम् अस्माभिः एषः श्लोकः पठितः आसीत्। अधुना अस्य श्लोकस्य तत्र किम् अत्र वक्तुम् इच्छति ग्रन्थकारः, तत् अस्माभिः द्रष्टव्यं वर्तते। समीचीनम्। श्लोकस्य अन्वयः तथा क्लिष्टः नास्ति, सामान्यः अन्वयः अस्ति। तथापि एकवारं पश्यन्तु। नाम
भिन्नलिङ्गानां नाम भिन्नलिङ्गाः केचन शब्दाः भवन्ति खलु कश्चन शब्दः स्त्रीलिङ्गे अस्ति कश्चन शब्दः पुल्लिङ्गे अस्ति कश्चन शब्दः नपुंसकलिङ्गे वर्तते अथ तादृशभिन्नभिन्नलिङ्गवन्तः ये शब्दाः सन्ति तेषां शब्दानां भेदाख्यानाय भेदस्य आख्यानं भेदाख्यानम् आख्यानं नाम कथनं तर्हि भिन्नलिङ्गानां भेदस्य कथनम् अथवा भेदस्य प्रतिपादनम् अत्र भेदस्य प्रतिपादनम् अथवा भेदस्य आख्यानं कथनं वा वर्तते तदर्थम् अत्र मया द्वन्द्वः न कृतः एवम् अन्वयः अस्ति सम्यक् भिन्नलिङ्गानां भेदाख्यानाय अत्र मया इति अध्याहारः कर्तव्यः सम्यक् नाम कोशकारेण अत्र द्वन्द्वः न कृतः अस्ति द्वन्द्वः भवद्भिः समासाः श्रुताः स्युः तेषु समासेषु एकः समासः प्रसिद्धः द्वन्द्वः अपि अस्ति यस्य च सामान्येन लक्षणमुच्यते यत् तत्र सर्वपदार्थप्रधानः द्वन्द्वः अथवा उभयपदार्थप्रधानः द्वन्द्वः यस्मिन् समासे सर्वेषामपि पदानाम् अर्थस्य प्राधान्यं भवति सः द्वन्द्वः भवति तद् वयं निदर्शनत्वेन नाम सद्यः सामान्यार्थम् अस्य श्लोकस्य कथयन् अस्मि विशिष्टार्थं वयं तत्र अस्य सोदाहरणचर्चां यदा करिष्यामः तदा विशिष्टार्थः अपि कथयिष्यते तर्हि मया अत्र भिन्नलिङ्गाः सन्ति ये शब्दाः तेषां भिन्नलिङ्गानां शब्दानां भेदस्य आख्यानाय द्वन्द्वः न कृतः अपि च किं किं न कृतः कः कः न कृतः इति चेत् एकशेषः अपि न कृतः समीचीनं तत्र व्याकरणशास्त्रे अथवा संस्कृतभाषायां शब्दानाम् एकशेषनियमः कश्चन भवति तदपि अहं यदा सोदाहरणं प्रतिपादयिष्यामि एतत् श्लोकं तस्मिन् समये विस्तरेण सरलतया वदिष्यामि यैः किञ्चित् आधारभूतं व्याकरणं पठितम् अस्ति ते तु कदाचित् जानीयुः ये न जानन्ति ते अपि चिन्तां न कुर्वन्तु सरलतया बोधः भविष्यति तर्हि अग्रे किं न कृतः कः न कृतः मया शङ्करः अपि न कृतः मया तर्हि पश्यन्तु सरलतया अध्येतारः भिन्नभिन्नलिङ्गानां शब्दानां भेदं जानीयुः भेदः किमर्थं ज्ञातव्यः भेदः एतदर्थमेव ज्ञातव्यः एषः शब्दः पुल्लिङ्गे एव अथ पुल्लिङ्गे एषः शब्दः स्त्रीलिङ्गे एषः शब्दः नपुंसकलिङ्गे एवं रीत्या यदा शब्दानां लिङ्गधर्मः सम्यक्तया ज्ञातः भविष्यति तेषां भेदः ज्ञातः भविष्यति तदा एव खलु वाक्यसंरचनायां तस्य कृते साहाय्यता भविष्यति तदा सः अवगमिष्यति आम् एषः शब्दः स्त्रीलिङ्गे अस्ति अतः स्त्रीलिङ्गे विद्यमानेन एतेन शब्देन मया अस्य विशेषणपदं वा अथवा सर्वनामविशेषणपदं वा स्त्रीलिङ्गे एव योजनीयम् अस्ति इति स्पष्टता भविष्यति सम्यक् अतः कोशस्य अपेक्षा महती भवति सम्यक् तर्हि शङ्करः नाम कः मिश्रणं कीदृशं मिश्रणम् अत्र विवक्षितं वर्तते तत्सर्वम् उदाहरणे कथयिष्यामः कथं मिश्रणं भवति इत्यादिकं तादृशं मिश्रणमपि न कृतम् अत्र सम्यक् वस्तुतः केषां न कृतं भिन्नलिङ्गानां शब्दानां नाम भिन्नलिङ्गशब्दानामेव द्वन्द्वसमासः न कृतः भिन्नलिङ्गशब्दानामेव एकशेषः अपि न कृतः भिन्नलिङ्गशब्दानामपि शङ्करः अपि न कृतः वर्तते मया नाम यथेष्टं यथा मनसि आगतं तथा शब्दानां मिश्रणं तथा न कृतवान् अहं तेन पठितारः भवन्तः भ्रान्ताः स्युः अतः तथा न कृतवान् अस्मि अत्यन्तं सरलतया अत्र शब्दान् लिखितवान् अस्मि इति महोदयस्य अभिप्रायः अपि च कीदृशानां भिन्नलिङ्गानाम् अनुक्तानां ये एतावता कोशे न उक्ताः सन्ति प्रथमतया यः शब्दः वक्तव्यः अस्ति सम्यक् प्रथमतया यस्य शब्दस्य लिङ्गं वक्तव्यम् अस्ति तस्य शब्दस्य अथवा तादृशानां शब्दानां कथनाय
द्वन्द्वः अपि न कृतः, एकशेषोऽपि न कृतः, सङ्करोऽपि न कृतः वर्तते। परन्तु येषां तु लिङ्गं क्वचित् उक्तम्। सम्यक्, यथा प्रथमे वर्गे केषाञ्चन शब्दानां लिङ्गम् उक्तम् अस्ति, अन्यस्मिन् वर्गे अन्यस्मिन् अर्थे सः शब्दः वक्तव्यः अस्ति चेत् तर्हि तत्र तु कदाचित् द्वन्द्वः अपि कृतः भवति, एकशेषोऽपि कृतः भवति, सङ्करः अपि कृतः भवति। तद् अहं यदा सोदाहरणं वदिष्यामि एतां द्वितीयां परिभाषां, तदा भवन्तः इतोपि स्पष्टतया अवगमिष्यन्ति। किञ्च क्रमाद् ऋते, ऋते भवति विना, विना इत्यर्थे ऋते इति अव्ययं भवति, नाम क्रमाद् ऋते, नाम कश्चन क्रमः अस्ति तत्र, पुल्लिङ्ग स्त्रीलिङ्ग नपुंसकलिङ्ग शब्दाः मया क्रमशः उक्ताः भवन्ति, तत् क्रमं विना, नाम यत्र तु लिङ्गानां विशिष्टः कश्चन क्रमः वर्तते, तत्र तु शब्दाः उक्ताः वर्तन्ते, कदाचित् पुल्लिङ्गं पूर्वं स्त्रीलिङ्गं पश्चात् एवं रीत्या अस्ति, परन्तु यत्र क्रमः नास्ति, विशेषेण शब्दस्य एव धर्मः परिचाय्यते, तत्र तु मया द्वन्द्वः न कृतः अस्ति, एकशेषः न कृतः अस्ति, सङ्करः न कृतः अस्ति। सम्यक्, क्रमादृते इत्यनेन इतोपि किं वक्तुम् इच्छतीति सूक्ष्मतया व्याख्याभागं पुरस्कृत्य अपि वयं विचारं करिष्यामः मान्याः। सम्यक्, एताः परिभाषाः सन्ति, यथा मया पूर्वं तत्र व्याकरणशास्त्रस्य उदाहरणं दत्तमासीत् खलु, नाम समग्र अष्टाध्यायी यदि अवगन्तव्या अस्माभिः, तर्हि प्रथमे पादे अथवा प्रथमे पादे, नाम अष्टाध्यायी प्रथमे पादे विशिष्टानि संज्ञासूत्राणि अथवा अपि च परिभाषासूत्राणि सन्ति, तेषाम् अवगमनम् अपेक्षितं, तदा एव अग्रे अष्टाध्यायी अवगन्तुं शक्यते। एवमेव कोशः सम्यक्तया अग्रे अवगन्तव्यः, तर्हि इमाः प्राधान्येन तिस्रः परिभाषाः वर्तन्ते, यत्र लिङ्गज्ञानोपायः उक्तः वर्तते। यथा अस्य ग्रन्थस्य नाम किं, नाम लिङ्गानुशासनम् इति अस्ति। नाम नाम पदं, नाम सुबन्तं पदं, सुबन्तं पदं, तस्य किं लिङ्गम् अस्ति, कस्मिन् लिङ्गे सः शब्दः अस्ति, तस्य पर्यायशब्दाः के वर्तन्ते, कश्च तेषाम् अर्थः अस्ति इति सर्वं तत्र ज्ञायते। सम्यक्, अतः इमाः तिस्रः परिभाषाः सन्ति। एका परिभाषा तु पूर्वं पठिता, द्वितीया परिभाषा नाम श्लोकरूपा परिभाषा एषा अस्ति इति अवगन्तव्यं। परितः भाषते नियमान्, या सा परिभाषा भवति, अथवा अनियमे नियमकारिणी या भवति सा परिभाषा भवति। अग्रे बहवः अनियमाः आगमिष्यन्ति अस्माकं पुरतः, नाम भोः न ज्ञायते मनः पटः, पटः एतस्यान्ते अह इत्युच्यते, तर्हि तत्र तु अह इति पटः इत्यत्र अह इति श्रूयते पुल्लिङ्गे इत्युक्तं, तर्हि मनः इत्यत्रापि अह इति श्रूयते, कथमिदं नपुंसकलिङ्गे अस्ति। तर्हि लिङ्गनिर्धारणे कश्चन अनियमः अथवा कश्चन सन्देहः पुरतः उपस्थितः भविष्यति। तादृशस्य सन्देहस्य निवारणाय एव आदौ एव स्वग्रन्थस्य एतत् परिभाषा वचोभिः नियमान् कथयन् अस्ति ग्रन्थकारः। सम्यक्, अस्तु, एषः तु मया सामान्यः अर्थः अत्र उक्तः। इदानीम् अत्र सोदाहरणं किञ्चित् वयं चिन्तनं करिष्यामः। यथा तत्र भेदाख्यानाय मया द्वन्द्वः न कृतः इति, यथा उदाहरणाय एकः शब्दः अस्ति देवता। सम्यक्, देवता इति शब्दः स्त्रीलिङ्गे भवति, नित्यस्त्रीलिङ्गे। एकः शब्दः भवति दैवतम्, क्षन्तव्यः लेखने दोषः, दैवतम् इति भवति, नपुंसकलिङ्गे दृश्यते। एवमेव एकः शब्दः भवति अमरः इति। एते त्रयः अपि शब्दाः यस्य बोधं कारयन्ति सः भवति कश्चन देवः। यथा उदाहरणाय श्रीकृष्णः मम देवता अस्ति। श्रीकृष्णः तु अस्ति पुमान्, पुल्लिङ्गे अस्ति, परन्तु देवता शब्दः स्त्रीलिङ्गे एव भवति। नाम कस्यचन
पुरुषस्य कृते अपि अस्य प्रयोगः भवितुम् अर्हति, स्त्रियै अपि प्रयोगः भवितुम् अर्हति, नपुंसकाय अपि प्रयोगः भवितुम् अर्हति। शब्दगतः धर्मः। दुर्गा मम देवता, रामः मम देवता, अखिल ब्रह्मांड नायक भूतं तद् ब्रह्म, ब्रह्म शब्दः नपुंसकलिङ्गे अपि भवति, ब्रह्म ब्रह्मणि ब्रह्माणि, तद् ब्रह्म मम देवता। तर्हि विशेष्यपदं कस्मिंश्चिदपि लिङ्गे स्यात् नाम, परन्तु देवता शब्दस्तु स्त्रीलिङ्गे एव भवति। एवमेव अस्ति दैवतं, सम्यक्। एतद् नपुंसकलिङ्गे अस्ति, देवतार्थे एव, देवार्थे एव, समीचीनम्। एवमेव अमरः इति शब्दः अस्ति। अमरशब्दः नाम न म्रियते यः कदापि, यस्य मरणं न भवति, सः अमरः, सः अपि कः भवति? देवः भवति, देवता भवति। तर्हि समानः अर्थः अस्ति। तर्हि अमरकारः वदति मया एतेषां एतादृशानां शब्दानां भेदः ज्ञातः भवतु। अर्थः समानः स्यात् नाम, परन्तु देवता शब्दः स्त्रीलिङ्गे अस्ति, दैवतम् इति नपुंसकलिङ्गे अस्ति, अमरः इति पुल्लिङ्गे अस्ति इति भेदः स्पष्टतया ज्ञातः भवतु। तदर्थं मया देवता दैवतामराः, यदि अहं द्वन्द्वसमासं करिष्यामि, कुर्यामि यदि, तर्हि एवं पदं भविष्यति। यथा रामश्च श्यामश्च घनश्यामश्च इति वदामः खलु, तद्वद् नाम रामश्च श्यामश्च घनश्यामश्च एतस्य द्वन्द्व इतरेतरयोगद्वन्द्वं यदि कुर्मः तदा किं स्यात्? रामश्याम घनश्यामः एवं भवति खलु। एवम् अत्रापि यदि अस्माभिः द्वन्द्वः कृतः देवता च दैवतं च अमरश्च, तर्हि अत्र देवता दैवतामराः इति समग्रम् अपि पदम् इदानीम् एतत् पुल्लिङ्गे अस्ति। किमर्थं पुल्लिङ्गे अस्ति? भवन्तः चिन्तयेयुः, भोः अत्र तु नपुंसकलिङ्गे अपि एकः शब्दः अस्ति, अत्र तु स्त्रीलिङ्गे अपि एकः शब्दः अस्ति, अतः अस्य समस्तपदस्य स्त्रीलिङ्गं वा नपुंसकलिङ्गं वा किमर्थं न स्वीक्रियते इति चेत्, अस्तु तदर्थं व्याकरणे अपि नियमः अस्ति, परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः। द्वन्द्वसमासे अन्तिमपदस्य यत् लिङ्गं भवति तत् लिङ्गमेव समग्रस्य द्वन्द्वसमासस्य भवति। तर्हि समग्रस्य द्वन्द्वसमासस्य अत्र पुल्लिङ्गं दृष्ट्वा कदाचित् भवन्तः पाठकाः भ्रान्ताः स्युः, अरे देवता दैवतामराः इत्येतत् पुल्लिङ्गं श्रूयते रामाः इतिवत्, तर्हि देवता शब्दः पुल्लिङ्गे स्यात्, दैवतशब्दः अपि पुल्लिङ्गे स्यात्, अमरशब्दस्तु पुल्लिङ्गे भवेदेव। अतः एतादृशं समस्तपदं दृष्ट्वा भवन्तः अध्येतारः कदाचित् भ्रान्ताः स्युः। तथा न भवेत्। तथा तदर्थमेव मया अत्र द्वन्द्वः न कृतः। द्वन्द्वः पृथक् पृथक्तया उक्तं वर्तते। ये शब्दाः एतावता न उक्ताः सन्ति अत्रापि अवधानं कर्तव्यं। नाम प्रथमतया यान् शब्दान् कथयिष्यति ग्रन्थकारः इति भेदाख्यानाय मया द्वन्द्वः न कृतः इति एतस्याः पङ्क्तेः आशयः। अग्रिमामपि पङ्क्तिं पठिष्यामः। एषा पङ्क्तिः अवगता वा? कस्यचन अत्र प्रश्नः अस्ति चेत् प्रष्टुं शक्नुवन्ति, अन्यथा अहम् अग्रे गच्छामि। मध्ये मध्ये प्रश्नानाम् अवसरमपि दास्यामि, परन्तु यत्र विषयः नाम विषयस्य कश्चन विषयः अथवा विषयस्य कश्चन अवान्तरभागः समाप्तः भवति, ततः अनन्तरमपि प्रश्नान् स्वीकर्तुं शक्नुमः, अन्यथा सर्वान्ते तु प्रश्नाः भवन्ति, क्लेशः नास्ति। अस्तु, अग्रे पश्यन्तु। एकशेषः अपि मया न कृतः इति कथयति। यथा तत्र उदाहरणाय कोशवाक्यमेकं वर्तते। खन्नभः श्रावणो नभाः, खन्नभः श्रावणो नभाः इति अस्ति। क्वचित् कोशे एषा पङ्क्तिः अस्ति। एतां पङ्क्तिं वक्तुम् अहम् एकशेषं न कृतवान्। यदि एकशेषः स्यात् तर्हि पदं कथं स्यात्, तर्हि पङ्क्तिः कथम् एषा स्यात् तदपि पश्यन्तु।
खश्रावणौ तु नभसि पश्यन्तु खश्रावणौ तु नभसि अपि च अत्र किञ्चिदेतदपि वक्तुम् इच्छामि भवत्सु येषां व्याकरणज्ञानं किञ्चिदपि नास्ति अथवा इनिशियली भवन्तः किमपि प्राप्नुवन्तः सन्ति व्याकरणज्ञानं कुतश्चित् तर्हि भीताः मा भवन्तु अत्र यावत् शक्यम् अवगमनं भवति तावत् पश्यन्तु किमपि न भवति चेत् अवधानेन शृण्वन्तु कालानन्तरं गच्छता कालेन श्रवणसंस्कारः अयं नाम श्रुतः एषः विषयः अयम् अवश्यं क्वचित् फलवान् भवति येषां तु किञ्चित् व्याकरणज्ञानम् अस्ति अथवा सम्यक् व्याकरणज्ञानम् अस्ति तेषां तु पूर्णतया अवगमनं भविष्यति तथापि अहं यतमानः यत् भवतां सम्यक्तया सरलतया च तत्र बोधः भवतु मान्यः वयं द्वितीयं विषयं द्वन्द्वः न कृतः इति विषयसोदाहरणं दृष्टः इदानीम् एकशेषः अपि न कृतः नैकशेषः एकशेषः अपि न कृतः किमर्थं न कृतः भिन्नलिङ्गानां भेदाख्यानाय नाम भेदं भवन्तः सम्यक्तया जानीयुः तदर्थं न कृतः इति इदानीं पश्यन्तु कोशस्य वस्तुतः पङ्क्तिः अस्ति एषा अग्रे आगमिष्यति खन्नभः श्रावणो नभाः इति आकाशस्य नामानि वर्तन्ते इमानि तत्र खम् इति नपुंसकलिङ्गे अस्ति नभः इत्यपि नपुंसकलिङ्गे अस्ति नभः नभसि नभांसि नभस् इति शब्दः भवति श्रावणः इति पुल्लिङ्गे अस्ति पुनः नभाः इति पुल्लिङ्गे अस्ति एकवचनं नभस शब्दः नभाः नभसौ नभसा नभसः नभसं नभसौ नभसः एवं रूपाणि भवन्ति सम्यक् तर्हि वस्तुतः तु अत्र खम् इति दृष्ट्वा यथा पत्रं पर्णं व्यञ्जनम् इत्यादि शब्दानाम् अन्ते अम् अम् इति दृश्यते तत्र खम् इति दृष्ट्वा ज्ञायते नाम रूपभेदेन ज्ञायते खम् इति नपुंसकलिङ्गे अस्ति अतः तस्य साहचर्य कारणात् नभः इति शब्दः अपि अत्र नपुंसकलिङ्गे अस्ति इति निर्णयं कुर्मः वयं यत् गतपरिभाषा अनुसारेण या पूर्वपरिभाषा अथवा श्लोकः पठितः तदनुसारेण श्रावणः इत्यत्र पुल्लिङ्गे अस्ति यथा रामः अथवा तदेव रामो हसति रामो गच्छति नाम सन्धिकार्यमस्ति अत्र वस्तुतः विसर्गः एव अत्र भवति सम्यक् श्रावणः पुल्लिङ्गे अस्ति अतः तस्य साहचर्यकारणात् नभाः नभः इति दृष्ट्वा भवन्तः बहुवचनस्य शङ्कां न कुर्वन्तु नभसि इति शब्दस्य प्रथमविभक्ते एकवचने नभाः द्विवचने नभसौ बहुवचने नभसः नभसं नभसौ नभसः नभसा नभोभ्याम् एवं रीत्या रूपाणि भवन्ति अस्य अत्र तु नपुंसकलिङ्गे तु नभस् शब्दः यथा मनस् शब्दस्य रूपाणि श्रुतानि स्युः भवति मनः मनसि मनांसि तद्वत् नभः नभसि नभांसि इत्येवं रीत्या रूपाणि भवन्ति तर्हि अत्र मया एकशेषः न कृतः पश्यन्तु इदानीम् एकशेषः किञ्चित् अवगन्तव्यः रामशब्दस्य प्रथमविभक्तेः एकवचने किं रूपं भवति मान्यः रामः क्षन्तव्यः रामः इति भवति तर्हि यदा वयं रामशब्दं साधयामः तदा वयं किं कुर्मः राम इति प्रातिपदिकं स्वीकुर्मः तदनन्तरं किं कुर्मः सुप्रत्ययम् आनयामः सुप्रत्ययस्य स्थाने रु भवति तस्य ऋ अवशिष्यते तस्य विसर्गः भवति तत्र काचित् प्रक्रिया वर्तते पाणिनेः सूत्राणि प्रवृत्तानि भवन्ति रामः इति रूपं साधयामः खलु इदानीं द्विवचने किं कुर्मः द्विवचने नाम यदा द्वौ रामौ अस्माभिः विवक्ष्येते तदा किं क्रियते तदा प्रातिपदिकद्वयं स्वीकुर्मः राम राम एवं स्वीकुर्मः तौ प्रत्ययः आगच्छति परन्तु भवन्तः सर्वदा अवधानं कृतवन्तः स्युः यद्विवचने तु राम रामौ इति रूपं तु कदापि न भवति एतत् रूपं तु अशुद्धं भवति रूपं तु यद् भवति तत्तु अस्माभिः अद्यावधि रामौ इत्येव श्रुतं द्विवचने एतत्तु कदापि न श्रुतम् एतत्तु अशुद्धं रूपं भवति तर्हि तत्र किम् उच्यते व्याकरणस्य पञ्चवृत्तयः सन्ति तासु पञ्चसु वृत्तिषु ताः वृत्तयः एवं भवति भवद्भिः श्रुताः अपि स्युः कृत्तद्धितसमासैकशेषसनाद्यन्तधातुरूपाः पञ्चवृत्तयः तत्र अहम् अधुना बहु विस्तरेण न वदामि अधुना यावत् अस्माकं कृते अपेक्षितं तावदेव वदामि
तासु पञ्चवृत्तिषु एका वृत्तिः भवति एकशेषः, नाम यत्र द्वौ स्तः अथवा त्रयः वा बहवः वा भवन्ति तेषु एकः एव अवशिष्यते। तर्हि अत्रापि राम राम इत्यनयोः मध्ये कस्यचन एकस्य एव शेषः भवति, एकः गच्छति। एकः यदा गच्छति तदा अत्र स्थितिः भवति राम औ। सम्यक्, राम औ। तदनन्तरं तदनन्तरम् अत्र सन्धिकार्यं भवति, वृद्धिः इति सन्धिः भवति राम औ इत्यवस्थायाम् एतद् आहत्य मेलनेन रामौ इति रूपं जायते। अहम् अत्र अधिकं व्याकरणप्रवचनं कर्तुं नेच्छामि, परन्तु भवद्भिः मूलस्य एषः विषयः यदि अवगन्तव्यः, नैकशेषः, तदर्थं भवद्भिः किञ्चित् एकशेषः कः भवति, कीदृशः भवति तदवगन्तव्यम्। तत्र तदेव यथा द्विवचनविवक्षायां नाम एकवचनविवक्षायाम् एकं प्रातिपदिकम् उत्पद्यते, द्विवचनविवक्षायां प्रातिपदिकद्वयं स्वीकरणीयं भवति। एवं बहुवचनविवक्षायां त्रीणि प्रातिपदिकानि शतं सहस्रं लक्षः लक्षशः वा कोटि प्रातिपदिकानि अपि भवेयुर्नाम, परन्तु तत्र शेषः तु एकः एव भवति। तदर्थं पाणिनेः अनुशासनं वर्तते, अष्टाध्यायी अस्ति, स्वरूपाणाम् एकशेष एकविभक्तौ इति एतादृशानि सूत्राणि वर्तन्ते। अतः अस्माकम् अमरकोशकारः किं कथयति, यथा पश्यन्तु अत्र नभः इति नपुंसकलिङ्गे अस्ति, नभाः इति पुल्लिङ्गे वर्तते। अत्र उभयत्रापि यः शब्दः अस्ति सः नभस् इत्येव अस्ति। यथा रामौ इत्यत्र मूलशब्दः कः, राम। तर्हि इदानीं यदि नाम नभस् इति शब्दः उभयत्र समानशब्दः, नभः इत्यत्र सः एव शब्दः, नभः इत्यत्रापि सः एव शब्दः, अर्थः अपि द्वयोः समानः, लिङ्गभेदः अस्ति। परन्तु लिङ्गभेदः अस्ति, अर्थः अपि लिङ्गभेदः अस्ति, परन्तु अर्थः समानः अस्ति, अनयोः रूपमपि समानम् अस्ति, नभस् इति। तर्हि व्याकरणे तु तत्र एकः नियमः अपि अस्ति यत् स्वरूपाणां तु एकः एव शेषः अवशिष्यते, एकः एव अवशिष्यते। तथा चेत् यदि अत्र एकशेषं कृत्वा रूपं वक्तव्यं स्यात् तर्हि रामौ इतिवत् कदाचित् यथा नभस् शब्दस्य अथवा मनस् शब्दस्य द्विवचने किं रूपं भवति, मनसि, तद्वत् अत्रापि नभसि। एतद् वक्तुं शक्यते खलु एकशेषं कृत्वा, अथवा पुल्लिङ्गपक्षे एकशेषः यदि कर्तव्यः तर्हि तत्र नभसौ इति वक्तुं शक्यते स्म खलु। नपुंसकलिङ्गे वक्तव्यं चेत् कदाचित् पङ्क्तिः एवम् आगच्छति स्म, खश्रावणौ तु नभसि। पुल्लिङ्गे यदि वक्तव्यं तर्हि खश्रावणौ तु नभसौ इति आगच्छति स्म। परन्तु यदि खश्रावणौ तु नभसि नाम नभस् इत्यत्र नभः इत्यत्र विद्यमानं नभस् इति प्रातिपदिकं, नभाः इत्यत्र विद्यमानं च समानमेव नभस् इति प्रातिपदिकं, द्वयोः प्रातिपदिकयोः एकशेषं यदि अहं करोमि स्म, रामौ इतिवत् द्विवचने नभसि इति यदि वदामि स्म, तर्हि भवतां मनसि स्पष्टतया बोधः एव न भवति स्म। किम् अत्र द्विवचनेन विवक्षितम् अस्ति इति बोधः एव न भवति स्म। अस्तु, द्विवचनेन अत्र कदाचित् अस्माभिः ऊहा कृता अपि, नभस् नभस् एवं रीत्या शब्दद्वयं विवक्षितम् अस्ति इति यदि वयं पश्यामः, इति यदि अस्माभिः स्वीक्रियते स्म, एवं एतादृश अर्थः अपि स्वीक्रियते स्म, तर्हि नभसि इत्यत्र यत् प्रातिपदिकद्वयम् अस्ति तत् प्रातिपदिकद्वयस्यापि नपुंसकलिङ्गम् एव अस्ति इत्यपि मनसि बोधः भवति स्म। कदाचित् पुल्लिङ्गम् एव अस्ति इत्यपि कदाचित् बोधः भवति स्म। स्पष्टतया या विवक्षा अस्ति वाङ्मये प्रसिद्ध्या नभः इति नपुंसकलिङ्गे अस्ति, नभाः इति पुल्लिङ्गे अस्ति इति विषयः स्पष्टतया भवद्भिः न ज्ञायते स्म। एवमेव यदि नभसौ इति पुल्लिङ्गपरतया एकशेषं यदि करोमि स्म तत्रापि कदाचित् भवतां मनसि संशयः एव भवति स्म। नभसौ अर्थात् एकः नभस् इति शब्दः, अपरः नभस् इति शब्दः, तर्हि द्वयोः अपि पुल्लिङ्गता एव वा, अथवा पुल्लिङ्गता एव चेत् तर्हि द्विवचनेन निर्देशस्य का अपेक्षा, एकमेव वक्तुं शक्यते स्म नभाः इति। अतः एतादृशे भ्रमे पाठकाः भवन्तः न पतेयुः।
मम कोशः तत्र क्रिटिकल् अथवा क्लिष्टः न भवेत् तदर्थम् अहम् एकशेषादपि आत्मानं रक्षितवान् एकशेषः मया नैव कृतः अतः पृथक् उक्तवान् नभः तत्र खम् इत्यस्य साहचर्येण नभः इति नपुंसकलिङ्गे अस्ति शब्दः तु सः एव नभसः नभस् इति तदनन्तरं श्रावणः इति पुल्लिङ्गे उक्तवान् तदनन्तरं नभाः इति उक्तवान् शब्दः तु अत्र सः एव अस्ति अपि च भवन्तः सरलतया कोशपङ्क्तिं पठित्वा ज्ञास्यन्ति ओह् नभः नभशब्दः खम् एतस्य साहचर्यात् नपुंसकलिङ्गे अस्ति ओह् नभाः नभः इति रामाः इति बहुवचने न परन्तु श्रावणः इति एकवचने अस्ति पुल्लिङ्गे खार्थे अर्थात् आकाशार्थे तद्वत् एतदपि एकवचने अपि च पुल्लिङ्गे अस्ति इति विवक्षा अस्ति अस्मिन् वचने कुत्र नैकशेषः मया कृतः नाम एकशेषः न कृतः भिन्नलिङ्गानां भेदाख्यानाय इति अपि च एतत्तु निदर्शनाय मया एकम् उदाहरणम् अत्र दत्तं सम्यक् अग्रे अग्रे समग्रे अपि कोशे अस्माभिः एतत् टेक्निक्स् अप्लै करणीयं भविष्यति नाम एतत् इमाः परिभाषाः आसां परिभाषाणां समन्वयनं कृत्वा अस्माभिः ज्ञातव्यं भविष्यति एवम् अर्थः उत्पद्यते एवम् अस्य शब्दस्य अयम् एतल्लिङ्गम् एवं रीत्या ज्ञातव्यं वर्तते आधारभूताः परिभाषाः इमाः सन्ति यदि अयम् आधारः भवतां दृढः जातः कदाचित् एवमपि भवति तदहम् अन्यत्र अपि कक्षासु वदामि अत्रापि वदामि यदि भवन्तः जानन्ति स्मारयामि कदाचित् केचन विषयाः शास्त्रीयाः पारिभाषिकाः विषयाः एकवारश्रवणेन बुद्धौ पूर्णतया नापि उपविशन्ति परन्तु अस्माभिः ते विषयाः पुनः पुनः श्रोतव्याः भवन्ति चिन्तनं पुनः पुनः एकाग्रे वातावरणे उपविश्य पुनः पुनः चिन्तनं करणीयं भवति निश्चयेन अवगम्यते किमपि अवगन्तुं न शक्यते इति तु नास्ति एव तर्हि एवं रीत्या मया एकशेषः अत्र नैव कृतः वर्तते इति महोदयस्य तत्र अभिप्रायः वर्तते महोदय संशयः अस्ति पृच्छामि किम् अवश्यं महोदय भवत्याः नाम विजयलक्ष्मी जी कृपया वदन्तु अत्र खम् इत्यस्य साहचर्येण नभः इति नपुंसकं भवान् उक्तवान् आमां नभः इत्यस्य श्रावण इति शब्देन सह अपि साहचर्यं भवितुम् अर्हति खलु अतएव अस्माभिः प्राक्तनपरिभाषायां किं पठितं प्रायशः रूपभेदेन इति नाम इदानीं रूपभेदः यद्यपि सत्यं यथा नभः इति अस्ति अपि च यदि अत्र सन्धिकार्यम् अहं न कुर्यां तर्हि अस्य अन्ते अपि श्रावणः इत्यपि आगच्छति तर्हि यथा भवत्या उक्तं तर्हि अस्य साहचर्यम् एतेन सह स्वीक्रियताम् एतेन सह स्वीकृत्य अत्र नभशब्दः पुल्लिङ्गे भवति इत्यपि एकः अर्थः भवति परन्तु एतादृश संशयास्पदस्थलेषु केचन उपायाः अन्येपि आश्रयणीयाः भवन्ति यथा श्रावणो नभाः इति पदं दृष्ट्वा अपि अत्र श्रावणः नभाः इति पदद्वयं दृष्ट्वा अपि अत्र वयं निश्चयं कुर्मः यत् अत्र नभः एतस्य साहचर्यं श्रावणः इत्यनेन सह नास्ति परन्तु खम् इत्यनेन सह एव अस्ति तत् किमर्थम् एकं वदामि तत्र हेतुं युक्तिं हेतुं च शृणोतु महोदय अत्युत्तमः प्रश्नः अस्ति भवत्याः पश्यतु अत्र सर्वेपि शब्दाः कोशकारेण एकवचने उक्ताः खम् इति एकवचने अस्ति नभः इति एकवचने अस्ति श्रावणः इत्यपि एकवचने अस्ति ततः परम् अग्रे कोऽपि यदि एवं शङ्केत यत् नभाः इति बहुवचने अस्ति वा नैव नभः इति बहुवचने न भवति किमर्थं भवति तत्र युक्तिः एव एषा अस्ति यत् अत्र सर्वेपि शब्दाः एकवचने उक्ताः तर्हि नभः इति बहुवचने उक्त्वा सः किं करिष्यति नाम यथा रामाः वृक्षाः इत्यादिवत् नभाः इति बहुवचने उक्त्वा सः किं करिष्यति बहुवचने एतत् सूत्रं नास्ति एतत् एकवचने एव अस्ति अपि च पुल्लिङ्गे एव अस्ति एतत्
किमर्थं यतः इतः प्राक्तनः यः शब्दः उक्तः अस्ति सः पुल्लिङ्गे अस्ति, अतः तत् पुल्लिङ्गसाहचर्येण एषः शब्दः अपि पुल्लिङ्गे भवति। यदा एतस्य शब्दस्य पुल्लिङ्गता आगता अस्माकं पुरतः, नभः इति शब्दः पुल्लिङ्गे अस्ति, तर्हि अस्मात् अवशिष्टः यः शब्दः कः, नभः इति यत् अवशिष्टं यत् पदं नभः इति पदं, तर्हि तस्य किं लिङ्गं स्यात् इति जिज्ञासायां नैव नभः एतत् खम् एतस्य साहचर्यं भजते, अतः तस्य साहचर्येण एतस्य नपुंसकलिङ्गता स्वीकरणीया इति एवं रीत्या युक्तिभिः अपि केचन विषयाः महोदये अत्र ज्ञातव्याः भवन्ति। अस्तु महोदय, थिङ्किङ्ग् डिक्षनरी एवम् एवं थिङ्किङ्ग् डिक्षनरी तद् चिन्तनाधीनाः केचन विषयाः सन्ति। अत एव किम् उक्तवान् अत्रापि अवधारणं करणीयमान्यः, प्रायशः इति शब्दस्य अर्थः कः? प्रायशः नाम बहुशः, नाम 100% मध्ये 95-90% एवम् अस्ति। क्वचित् तथा नापि स्यात्, यत्र नापि स्यात् तत्र सः प्रकारान्तरेण लिङ्गनिर्देशं करिष्यति। अपि च अन्यापि अत्र युक्तिः अस्ति, अत्र युगलम् अस्ति, खन्नभः श्रावणो नभाः, लिङ्गद्वयस्य युगलम् अस्ति, अतः एतद् युगलं दृष्ट्वा अपि ज्ञायते नैव अत्र नभः एतस्य खम् एतेन नभः एतस्य साहचर्यत्वं खम् इत्यनेन अवगन्तव्यं, श्रावण एतस्य साहचर्य नभः एतस्य साहचर्यत्वं श्रावणः इत्यनेन सह अवगन्तव्यम् इति मन्ये। यदि कदाचित् केनचन बलात् नभः एतस्य साहचर्यं श्रावणः इत्यनेन सह कृतमपि तर्हि तदेव अनिष्टता भविष्यति। तर्हि नभः एतस्य साहचर्यं कुत्र केन सह, नभः एतस्यापि यदि एतेन सह तर्हि तु शब्दद्वयमपि कदाचित् पुल्लिङ्गे भवेत्। तथा चेत् नभः नभौ नभाः इति कोऽपि शङ्कां कुर्यात्, तर्हि यदि नभः एकवचने उक्तः एव, एकवचने नभः इति पदम् उक्तम् एव, तर्हि तस्य बहुवचने वक्तव्यस्य का अपेक्षा इत्यपि भ्रमाः भविष्यन्ति। अतः एतादृशविषयेषु तत्र अतएव खलु नाम परिभाषाः इमाः सन्ति, ततः परम् आचार्यः अपि भवति, येन आचार्येण नाम यद्यपि भवन्तः तु अत्र बहवः अधीतविद्याः सन्ति, तद् भवतां प्रश्नैः अपि ज्ञायते, परन्तु तादृशसमये व्याख्यानं कर्तव्यं भवति। यथा व्याकरणे एका परिभाषा अस्ति खलु, व्याख्यानतो विशेषप्रतिपत्तिः न हि सन्देहात् अलक्षणम् इति। व्याख्यानं कृत्वा अमरकारस्य अत्र विषयस्य समन्वयनम् अस्माभिः कर्तव्यं भवति। किञ्च एतत् नाम प्रायशः रूपभेदेन इत्युक्त्वा तर्हि अग्रिमः विषयः भवति वाङ्मयः। वाङ्मये नभसशब्दः द्विधा दृश्यते, पुल्लिङ्गे अपि दृश्यते, नपुंसकलिङ्गे अपि दृश्यते। अतः एतादृश यत्र किमपि कश्चन अधिकः भ्रमः जायमानः भवति तत्र आचार्यः अपि मार्गदर्शनं करोति। सत्यं, धन्यवादः। अस्तु विजयजी। तर्हि भेदाख्यानाय न द्वन्द्वः नैकशेषः न सङ्करः। न सङ्करः इत्यतः विषयः मया पाठनीयः वर्तते। एषः विषयः अग्रिमे पाठे पाठयिष्यते। चिन्ता नास्ति, परिभाषाः मन्दं चलिष्यन्ति, क्लेशः नास्ति, परन्तु अवधानेन एताः परिभाषाः अस्माभिः बुद्धौ उपस्थापनीयाः। परिभाषाणां समाप्त्यनन्तरं कदाचित् एतावान् कालः नापि गच्छेत् पङ्क्तेः समन्वयनार्थं। यद्यपि वस्तुतः अहं न जानामि, अहम् अत्यन्तं सूक्ष्मतया अत्र वदन्नस्मि, अथवा प्रौढं विषयं वदन्नस्मि, अथवा भवत्सु केषाम् एषः विषयः उपयोगाय अस्ति, केषां विषयः एषः उपयोगाय नास्ति, अहं न जानामि। यतोहि भवत्सु अत्यल्पाः जनाः एव मम परिचये सन्ति। 400 जनाः ये अत्र सन्ति तेषु अत्यल्पाः एव परिचिताः सन्ति। अन्ये तु स्व उद्देश्येन अत्र आगताः वर्तन्ते। अतः भवन्तः कोशे नाम तत्र समूहे अपि स्वकीयान् प्रतिस्पन्दान् उपस्थापयितुं शक्नुवन्ति। महोदय पाठः एतत् किञ्चित् एक्स्ट्रा एव सरलता जायमाना अस्ति, अथवा महोदय किञ्चित् अत्र तु बहु प्रौढत्वम् अस्ति, अथवा सम्यक् अस्ति इत्यादिकं यथा यथा भवतां प्रतिस्पर्धाः आगच्छन्ति अहं तदनुसारमपि प्रवृत्तः भविष्यामि। परन्तु सन्ति बहवः भवत्सु अत्र येषां सर्वमपि संस्कृतज्ञानम् आरम्भस्तरे अस्ति।
अतः प्रयासः तु उभयथा अस्ति, तेषामपि बोधः स्यात्, प्रौढाः ये भवन्तः सन्ति तैः यत् प्राप्तव्यं तदपि प्राप्तं स्यात्। ये तु मध्यस्तरे सन्ति, अहं प्रौढोऽपि अस्मि केचन, परन्तु आधारभूतेषु विषयेषु अपि क्वचित् संशयः अस्ति, तर्हि तेषां कृते अस्माकं वीडियो रेकार्ड् अस्ति एव, सः तत्र फार्वर्ड् कृत्वा अग्रे गत्वा अपेक्षितान् मुख्यान् अंशान् अपि शृणुयात्। अतः चालयामः, भवतां सहयोगेन एतां कक्षां यावत् शक्यं चालयिष्यामः। अस्तु मान्याः, तर्हि भवत्सु इदानीं यदि कोऽपि प्रश्नः इतोपि अस्ति सः प्रश्नः उपस्थापनीयः, अन्यथा वयं तत्र अद्यतनपाठस्य अस्य उपसंहृतिम् अत्र करिष्यामः मङ्गलमुखेन। महोदय तत्र श्रूयते वा? श्रूयते वंशी महोदय, तत्र भवतः ध्वनिमुद्रणं तत् उक्तवान् किल, श्लोकानां ध्वनिमुद्रणमपि स्थापयति, तत्रापि कृपया स्थापयतु। यतोहि तत्र एकवारं तत् पुनः पठनं भवति, श्लोकानां रटनं भवति, तत्र सम्यक् भवति। नाम ध्वनिमुद्रणं नाम समूहे स्थापनीयम्। हा, तत्र टेलिग्राम् ग्रूप् मध्ये एकवारं भवान् उक्तवान् किल पूर्वस्मिन् कक्षायां, तत्र श्लोकानां ध्वनिमुद्रणं पारायणस्य ध्वनिमुद्रणं। सत्यं सत्यं, तदेव वक्षितं सत्यं, तदपि अस्ति। यतः बहूनां, यथा अत्र बहवः छात्राः अपि युक्ताः सन्ति, बहूनां छात्राणाम् अत्र तत्र इदमपि उद्देश्यं भवति, स्पर्धार्थं सिद्धता करणीया, अर्थः तु नापेक्षितः भोः अस्माकं सद्यः। अतः मम मनसि निश्चयेन सोऽपि विचारः अस्ति, निश्चयेन तद्दिशि अपि अहम् अचिरेण प्रवृत्तः भविष्यामि। यत् टापिक् निर्मितम् अस्ति, इण्टर्नल् टापिक् यदस्ति तत्र टेलिग्राम् ग्रूप् मध्ये, तत्र वयं पारायणस्यापि संस्थापयिष्यामः। तदं रिक्ते काले 50 श्लोकानाम् अथवा एकैकस्य वर्गशः रिकार्डिङ्ग् कृत्वा स्थापयिष्यामः। तदपि यूट्यूब् मध्ये अपि नेष्यामः, अत्र टेलिग्राम् ग्रूप् मध्ये अपि स्थापयिष्यामः। अचिरेण सापि व्यवस्था भविष्यति वंशीसुधा महोदये। अस्तु। अपि च स्पर्धायाः विषये अपि भवान् एकवारं वदति वा? तत्र हिमाचलप्रदेशे तत् स्पर्धायाः विषये तत् संक्षिप्तेन वक्तुं शक्नोति? आम् आम्, नाम शलाकापरीक्षा वा? आम् आम्, तस्मिन् विषये अपि एकवारं वदति चेत् सम्यक् भवति। ये जनाः तत्र आगन्तुम् इच्छन्ति तत्र ते अपि आगे गच्छेयुः। अस्तु अस्तु महोदय, तर्हि किञ्चिदहं तत्र दर्शयामि, एकक्षणम्, एकं तत्र फैल् मया उद्घाटनीयं स्यात्। पत्रकम् एकं दर्शयामि, हिमाचलप्रदेशसंस्कृतभारती एतदस्ति। कश्चन सन्देशः दृश्यते, नाट् एबल् टु सी द स्क्रीन्, इट्स् ओके, ऐ एम् शेयरिङ्ग् रैट् नौ। शेयर कीजिए यहाँ से, सेलेक्ट आइकन टू शेयर, ठीक है। तत्र आगच्छामः, कंटिन्यू कुर्मः, कंटिन्यू जातं एतत् पश्यन्ति मान्याः पत्रकं? नास्ति महोदय, PDF न दृश्यते तत्? पुनः प्रयते, किमर्थं न दृश्यते इति। शेर् कृतं, सिलेक्ट् ऐटम् टु शेर्, पौस् स्क्रीन् शेरिङ्ग्, स्टाप् स्क्रीन् शेरिङ्ग्। तर्हि सिलेक्ट् ऐटम् टु शेर् मध्ये यदा गच्छन् अस्मि, तत्र चूस् एप्स् मध्ये यदा गच्छामि तदा कण्टिन्यू करोमि। यस्, ओह्, मया पूर्वं PDF सिलेक्ट् न कृतं वा? अधुना प्रायः भवन्तः द्रष्टुं शक्ष्यन्ति। क्षणमेक, इदानीमेव आगच्छति। अधुना पश्यन्ति मान्यः, दृश्यते? आं, दृश्यते महोदय। एतत् सूचनारूपेण अस्ति। तत्र यद्यपि अत्र हिमाचलस्य अपि केचन छात्राः सन्ति, अस्माभिः संस्कृतभारती हिमाचलप्रदेशद्वारा तत्र प्रतिवर्षं हिमाचलप्रान्तस्तरीया शलाकापरीक्षा आयोज्यते मन्यः। नाम यद्यपि एषा हिमाचलप्रान्तजनेभ्यः एव अस्ति, नाम औट् आफ् हिमाचलजनाः अत्र भागग्रहणाय अर्हाः न भवन्ति। ये अखिलभारते तत्र
अखिलभारतीयाः छात्राः ये अत्र ग्रहणं कर्तुम् इच्छन्ति तेभ्यः अखिलभारतस्तरे अपि एषः कार्यक्रमः आयोज्यते। संस्कृतभारत्याः अखिलभारतीयः यः शलाकापरीक्षागणः अस्ति तेपि अत्र कार्यं कुर्वन्ति। परन्तु अस्माभिः हिमाचलप्रदेशे अस्मिन् पर्याये नाम पश्यन्तु एतत् जातमस्ति ह्यः परह्यः च आसीत् एषा शलाकापरीक्षा। तत्र लघुसिद्धान्तकौमुदी भवति आरम्भात् भुवादिगणपर्यन्तम् आसीत्। ज्योतिषे सूर्यसिद्धान्तः आरम्भात् त्रिप्रश्नाधिकारान्तः आसीत्। अपि च पाणिनीय अष्टाध्यायी समग्र अपि आसीत्। श्लोककण्ठपाठे भगवद्गीता समग्र आसीत्। अमरकोशकण्ठपाठः अपि तत्र तस्य प्रथमकाण्डः आसीत्। एतत्तु गतवर्षस्य विषयः जातः। इदानीम् अग्रिमवर्षे अस्माभिः अत्र किञ्चित् परिवर्तनानि कानिचन कृतानि। लघुसिद्धान्तकौमुदी तु एवमेव अस्ति, सूर्यसिद्धान्तः अपि एवमेव अस्ति। पाणिनि अष्टाध्यायी अस्माभिः अस्मिन् पर्याये समग्रा न स्थापिता, 4 एव अध्यायाः सन्ति। भगवद्गीता तु समग्रा अस्ति, अमरकोशपाठः अपि तथैव अस्ति। एतदतिरिच्य अस्माभिः प्राक्शास्त्रे प्रथमतः आरभ्य शास्त्रे प्रथमं यावत् 3 विषयाः इतोपि योजिताः। यथा तत्र एकं तु नीतिशतकं योजितम् अस्ति मान्यः, कण्ठस्थीकरणं केवलं कण्ठपाठः। अपि च तत्र मूलरामायणम् एकम् अस्ति, तदपि योजितवन्तः वयम् अस्मिन् पर्याये। अपि च तत्र तृतीयः नूतनः विषयः योजितः योगदर्शनं मान्यः। तस्य मूलसूत्राणि एव तत्र कण्ठस्थीकरणात् नाम मूलसूत्राणामेव कण्ठपाठपरीक्षा भविष्यति। अतः 8 परीक्षाः अग्रिमे पर्याये अस्माभिः कारयिष्यन्ते। तत्र नियमावली इत्यादिकं सर्वमस्ति। अस्य लेटेस्ट् पत्रकं निर्मास्यते, तदहं भवत्सु अपि अत्र उपस्थापयिष्यामि। अत्र पुरस्कारराशिः अपि अस्माभिः एवं रीत्या प्रथमस्थानं भवति 7100, द्वितीयम् एतावद् भवति, तृतीयम् 3100, चतुर्थं प्रोत्साहनम् अथवा सान्त्वनपुरस्कारं 2100 एवं रीत्या भवति। अपि च यथा भवन्तः अपि जानीयुः, संस्कृतभारती तादृशी संस्था या समाजाय कार्यं करोति, समाजात् एव स्वीकरोति। अस्मिन् पर्याये अस्माकम् अत्र पुरस्कारराशिः आसीत्, एतासां 5 स्पर्धानाम् आहत्य पुरस्कारराशिः आसीत् 8700। तत् अस्माकं कार्यकर्तारः, लोके अन्यदानिनः सज्जनाः, हिमाचले अथवा हिमाचलात् बाहिकाः ये आसन् तेपि कश्चन प्रथमपुरस्कारस्य राशिं दत्तवान्, कश्चन द्वितीयस्य, कश्चन तृतीयस्य, कश्चन चतुर्थस्य, कश्चन एकस्याः स्पर्धायाः 4 पुरस्काराणाम् अपि दत्तवान् राशिम्। अपि च अत्र पुरस्कारराशिं विहाय अस्माकं शलाकापरीक्षायाः आयोजने पादोन 2 लक्षं यावत् अथवा 2 लाखतः 2.5 लाख अभ्यन्तरे व्ययः आगच्छति। सः सर्वोऽपि व्ययः मान्यः समाजादेव आगच्छति, यथा सामर्थ्यं जनाः यच्छन्ति। कदाचित् अस्माकं सविधे धनं न्यूनं भवति चेदपि वयं भिक्षाटनाय गच्छामः, लोकं गच्छामः, पृच्छामः मान्यः यच्छन्तु, धनं यच्छन्तु। अतः अपि च शास्त्रे नाम एवमस्ति, अस्माकम् उत्तरभारते यद्यपि शास्त्रपरम्परा अस्ति, परन्तु सर्वेषु राज्येषु नास्ति। पुरा प्राक्काले तक्षशिला इति आसीत्, यत् क्षेत्रम् अधुना पाकिस्ताने अस्ति। तदनन्तरम् इदानीं वर्तमाने प्रसिद्धं विद्याक्षेत्रं नाम वाराणसी भवति, दक्षिणे शृङ्गेरी भवति, काञ्ची भवति, अथवा तत्र संस्कृतविश्वविद्यालयाः सन्ति, ते भवन्ति। परन्तु ततः अतिरिच्य सामान्यलोकः अपि, संस्कृतेपि सामान्यलोकः एकः अस्ति, नाम यथा संस्कृतमहाविद्यालयाः भवन्ति। हिमाचले 30तः अधिकाः संस्कृतमहाविद्यालयाः सन्ति, सर्वकारीयः प्लस् प्रैवेट्। अतः तत्र छात्राः एतादृशम् एकम् उपक्रमं दृष्ट्वा उत्साहिताः भवन्ति। यद्यपि बालबुद्धौ कदाचित् पुरस्कारराशिः अपि भवति, परन्तु केचन उत्तमाः बालाः अथवा किञ्चित् येषां बाल्ये एव बुद्धिः किञ्चित् प्रौढः भवति, ते कदाचित् पुरस्कारराशिम् अपि राशिः अपि महत्त्वं न पश्यन्ति। परन्तु अस्माभिः तु तत्र पठनीयं, परीक्षाव्याजेन वा पठनीयम् इति ते कृत्वा आगच्छन्ति। गतपर्याये अस्माकम् अत्र समग्र हिमाचलप्रान्तात् 43 छात्राः आसन्, अस्मिन् पर्याये 38 छात्राः आगताः। अस्मिन् पर्याये विषयाः अपि किञ्चित् वर्धिताः, अतः अग्रिमपर्याये कदाचित् ततोपि अधिकाः आगच्छेयुः। गतपर्याये हिमाचलस्य 11 संस्थाभ्यः छात्राः आगताः आसन्, अस्मिन् पर्याये 8 संस्थाभ्यः एव छात्राः आगताः सन्ति।
किञ्चित् न्यूनाः सन्ति अस्मिन् पर्याये, अतः एव अस्माभिः किञ्चित् सरलविषयाः अपि स्थापिताः अस्मिन् पर्याये, यथा नीतिशतकम्, अपि च मूलरामायणं 100 श्लोकाः एव तत्र सन्ति, वाल्मीकिरामायणस्य एव तत्र लघुरूपं भवति तत्, अपि च योगदर्शनं केवलं 194 सूत्राणि एव सन्ति। अस्तु, आरम्भे छात्रेण रटितानि, यत् कण्ठे अपेक्षितं खलु सूत्राणि, विद्या कण्ठे अपेक्षिता, कण्ठे यदा अपेक्षिता भवति कालानन्तरं तत्र मन्दं मन्दं बोधः अपि जायते, प्रयोजनाय च भवति, झटि झटि स्मरन्ति। अतः एतादृशं समाजकार्यमपि अस्माभिः क्रियते मान्याः, तत्र अस्मिन् पर्याये तत् सर्वं सम्पन्नम्। अहं वस्तुतः रात्रौ एव रात्रौ आरात्रि प्रयाणं कृत्वा एव ततः प्राप्तवान् अस्मि। एकक्षणाय अपि मया निद्रा न कृता अस्ति, परन्तु बुद्धौ क्वचित् अमरकोशकक्षा अस्ति, मम तु समयः अस्ति, सा निद्रा कुत्र गता अहं न जानामि। अतः शास्त्रीयविषये यदा आरब्धः भवद्भिः सह चर्चितुं, सा निद्रा अधुना नास्ति एव। अतः न ज्ञायते सा प्रेरणा कथं भवति, तादृशाः एव भवन्तः अमरकोशकक्षार्थम् आगताः, एतावत् सङ्ख्यायाम् आगताः, अतः अन्तः एका प्रेरणा लभ्यते, एते पिपठिषवः कर्तुम् इच्छन्ति, अतः अस्माभिरपि तत्र किमपि योगदानं करणीयम् इति अस्ति। अत्र मान्यः अस्माकं शलाका समितिः अपि काचित् अस्ति, तत्र संयोजकः कश्चन अस्ति, संयोजिका, एवं 8 जनाः, एते सर्वेपि महान्तः विद्वांसः सन्ति। अत्र एषः महोदयः यः प्रान्तमन्त्री अस्ति, एषः अपि महान् विद्वान् अस्ति, ज्योतिर्विदः, सर्वेपि स्वस्वक्षेत्रे निष्णाताः पण्डिताः सन्ति, तथापि समाजसेवादृष्ट्या एते समर्पिताः वर्तन्ते संस्कृतकार्यार्थम्। एतत् पुरातनं नाम गतवर्षस्य पत्रकं जातम्, अस्य वर्षस्य अपि पत्रकम् अस्ति एव। अपि च एतद् एकम् इतोपि उच्यते, यथा मया उक्तमेव, अस्माभिः अत्र एकमेकं नाणकम्, 1-1 रुपया जो है सब समाज से लिया है, समाजाय एव कुर्वन्तः स्मः। अतः दानिनः तु अत्र हिमाचलात् अपि सन्ति, परन्तु यदि भवताम् अपि परिचये केऽपि भारतात् बहिः एतादृशयज्ञे स्वयोगदानं कृत्वा आहुतिदानं कर्तुम् इच्छन्ति, सर्वेषां सर्वदापि अत्र स्वागतमस्ति मान्यः। अतः अस्तु, तत्र महोदयया किञ्चित् स्मारितं, वस्तुतः महोदय अन्यस्यामपि कक्षायां भवति, अतः क्षन्तव्यम्, अत्र सूचनां दातुं न शक्तवान्। टेलिग्राम् ग्रूप् मध्ये यत् दिनद्वयस्य कार्यक्रमः एषः आसीत्, अत्यन्तं नाम वयं तु वस्तुतः मासद्वयात् तत्र अनवरतं कार्ये एव आस्म, अतः सूचयितुं न शक्तवान्। ह्यः परह्यः च एषः कार्यक्रमः आसीत्, अग्रिमे वर्षे अक्टोबर् मासे पुनः भविष्यति मान्यः। अतः किञ्चित् अस्मिन् विषये अत्र उक्तं तावदेव। तावदेव खलु वंशी महोदय? धन्यवादः महोदय। जी महोदय। महोदय नमस्ते महोदय, रजनीश अस्मि महोदय। गतवर्गे महोदय एकं समस्तपदं कृतवन्तः, स्त्री पुं नपुंसकं। महोदय अत्र पुम् इत्यस्य प्रातिपदिकं किं, पुमस् अथवा पुम्? तत्र पुंस् अथवा पुम्? पुंस् इति यदि महोदय पुंस् इति अस्ति, तर्हि सकारस्य लोपः केन सूत्रेण जातः महोदय? अवश्यं महोदय, अधुनैव वदामि, तद् अहं स्क्रीन् शेर् कृत्वा वदामि चेत् भवतः इतोपि स्पष्टता भविष्यति। क्षणमेकम्, अत्यन्तम् उत्तमः प्रश्नः, एकक्षणं, कुत्र गतं शेर्? शेर् मेरे को क्या करना, ये करना, स्क्रीन् दृश्यते महोदय, वर्ड फाइल् दृश्यते वा? दृश्यते महोदय, दृश्यते। ओ, तर्हि तु उत्तमं, तर्हि मया पुनः अत्र न करोमि। वर्ड फाइल् दृश्यते खलु? अत्र आगच्छन्तु, वदामि मान्यः। पश्यन्तु, एषः एतत् समस्तपदम् अस्ति। कीदृशं पदमस्ति? समस्तपदं, नाम समासः जातः अस्ति। स्त्री च, मया विग्रहः अपि उक्तः आसीत् खलु, स्त्री च पुमाञ्च नपुंसकश्च, नपुंसकञ्च। नपुंसकशब्दः कस्मिन् लिङ्गे अस्ति? एकक्षणं वदामि, दृष्ट्वा वदामि, भ्रमः जायमानः अस्ति। नपुंसकं, नपुंसकशब्दः नपुंसकलिङ्गे एव अस्ति, क्षन्तव्यः। स्त्री च पुमाञ्च नपुंसकञ्च, स्त्री पुं नपुंसकानि। तर्हि यथा महोदय भवता उक्तं, भवता एषा स्पष्टता अस्ति, स्त्री इत्यत्र ईकारान्तः स्त्रीशब्दः, नपुंसक इत्यत्र अकारान्तः नपुंसकशब्दः तत्र पुल्लिङ्गे नपुंसकलिङ्गे। तर्हि यदा भवान् एतस्य अलौकिकविग्रहं कर्तुं गमिष्यति खलु, तदा स्त्री सु, तदनन्तरं पुंस् सु, एतत् किञ्चित् एतत् बहिः निर्गत्य एव बोधयामि, अर्थात् पृथक् पङ्क्तौ बोधयामि। अत्र पश्यन्तु,
स्त्रीसु पुंससु नपुंसकस्तु एतादृशी समासप्रक्रिया कदाचित् श्रुता स्यात् भवद्भिः दृष्टा स्यात्। यथा रामश्च कृष्णश्च इति लौकिकविग्रहः, रामसु कृष्णसु इति अलौकिकविग्रहः, चार्थद्वन्द्वसमासः, प्रातिपदिकसु लुक् इत्यादिकं सर्वं भवति खलु। तदनन्तरं किं भवति, एतेषां सुपां लुक् भवति, सुपो धातु प्रातिपदिकयोः लुक् जातः खलु। इदानीम् अत्र अवधानं कर्तव्यं, सुप् अत्र लुक् नाम सुपः लुक् जातः अत्र, परन्तु यः अत्र सुप् लुप्तः खलु सः प्रत्ययलक्षणत्वेन अत्र आश्रीयते। थोड़ा समय आगे व्याकरण में प्रवेश हो रहा हूँ। रजनीश जी, आपका व्याकरण का स्तर कितना है मुझे नहीं मालूम है, तथापि वदामि अहं। महोदय जानामि तर्हि सम्यक्, तर्हि उत्तमं तर्हि पश्यन्तु। तर्हि अत्र प्रत्ययलक्षणेन सुप्रत्ययः आगच्छति चेत् एतत् पदमेव अस्ति। किमस्ति? पदमेव अस्ति। पदं यदि अस्ति तर्हि अनुस्वारसकारयोः संयोगः अस्ति मन्यः। संयोगः अस्ति चेत् संयोगान्तस्य लोपः इत्यनेन सकारस्य लोपः भवति। अतः समासे पुम् इति श्रूयते। सम्यक्। अत्र इदानीं भवतः अग्रिमः संशयः कदाचित् भवितुमर्हति कि भैया अनुस्वार और सकार का संयोग कैसे? किम् अनुस्वारः संयोगः तु द्वयोः व्यञ्जनयोः भवति, द्वयोः हलोः भवति। अनुस्वारः किं स्वरः वा व्यञ्जनं वा इति चेत् यदि वयं महाभाष्यकारस्य हयवरटिसूत्रं पश्यामः, हयवरटिसूत्रभाष्यव्याख्यानवेलायां लक्ष्यानुरोधेन भगवता भाष्यकारेण अयोगवाहाः अकारोपरि अपि पठिताः वर्तन्ते, नाम स्वरेषु अपि एतेषां गणना भवति, किञ्च शर्षु अपि पाठः कृतः वर्तते, अर्थात् शर् प्रत्याहारे अपि अयोगवाहानां पाठः भवति। अनुस्वार विसर्ग जिह्वा मूली बोधमानी यमः इत्यादयः पञ्च अयोगवाहाः सन्ति खलु, तेषु अनुस्वारोऽपि एकः अयोगवाहः अस्ति। अतः एषः अनुस्वारः लक्ष्यानुरोधेन शर् प्रत्याहारेऽपि अन्तर्भवति, शर् प्रत्याहारश्च हल् प्रत्याहारेऽपि अन्तर्भवति, अन्ततः अनुस्वारः हल् अपि अस्ति। अतः अनुस्वाररूपस्य हलः सकारस्य च हलः संयोगः भवति। यथा प आदौ अस्ति, तदनन्तरम् उ अस्ति, तदनन्तरम् अनुस्वारः अस्ति। लेखनपरिपाट्याम् उपरि आगच्छति अनुस्वारः, वस्तुतः तस्य स्थानं तु उकारानन्तरमेव अस्ति। अतः अनुस्वारसकारयोः संयोगात् परम् अत्र सकारस्य संयोगान्तलोपकारणात् अत्र स्त्रीपुंसनपुंसकम् इति न भवति, अपि तु स्त्रीपुंनपुंसकम् इत्येव भवति। रजनीशवर्यः, स्पष्टं वा? अस्तु अस्तु महोदय, संयोगान्तस्य लोप इत्यनेन सूत्रेण महोदय सकारस्य लोपः। अस्तु अस्तु महोदय, एकम् अन्य प्रश्नः अपि अस्ति महोदय। तत्र तद् विशेषविधे क्वचित् महोदय यत् उदाहरणं भवान् उक्तवान् महोदय, भैरी स्त्री दन्दुभि महोदय, इदं वाक्यं तु व्याख्यानेन एव दत्तं, मूलसूत्रेण नास्ति न महोदय? मूलसूत्रं तु अस्ति महोदय भैर्यम् आनक्तदन्दुभिः। अतः केन प्रकारेण अत्र महोदय विशेषविधे वर्तते महोदय मूलसूत्रे? महोदय मूलसूत्रं भवता यत्र दृष्टम् एतत् श्लोकसङ्ख्यां वदति वा महोदय? 175 महोदय, पृष्ठ 73 महोदय, 370 175 खलु। एकक्षणम्, अधुना पश्यामि। किं भवन्तः एतत् मूलश्लोकं तु महोदय एतत् PDF पश्यन्तः सन्ति भवन्तः? आम् आं महोदय, PDF मध्ये महोदय। एकक्षणं गच्छामि। 370 पृष्ठ महोदय। एतत् PDF मध्ये एव खलु? आम् आं महोदय। 370, एकक्षणं पश्यामि। 370 पृष्ठे भवान् कथयति। अत्र पश्यतु, श्लोकसङ्ख्या अस्ति 176, नाम षष्ठः श्लोकः एषः अस्ति। फिफ्त् महोदय, पञ्चमः अस्ति महोदय, षष्ठः नास्ति महोदय। एकक्षणं पश्यामः। तद् मम सविधे यः सन्दर्भः अस्ति सः अशुद्धः अपि भवितुम् अर्हति। पीछे चलो।
73 महोदय, सप्ततिः। न पश्यन्तु, प्रथमस्य काण्डस्य सप्तमस्य वर्गस्य षष्ठः श्लोकः मम सविधे दर्श्यमानः अस्ति। एकवारं तत् पश्यामि, ततः परं भवदीयं सन्दर्भमपि पश्यामि। एकक्षणम्। अस्तु महोदय, अस्तु महोदय। एकक्षणम्। एतदस्ति चतुर्थः वर्गः। अग्रे गच्छामि। नाट्यवर्ग महोदय। एषः सप्तमः वर्गः। एकक्षणं। सप्तमे वर्गे अत्र आगतः, सप्तमवर्गः आगतः। श्लोकसङ्ख्या 6 इति दर्शयति मम सविधे। एकक्षणं। तस्य प्राक् अत्र उपरि महोदय, अत्र भेर्यां महोदय पश्यतु। एकक्षणं। स्याद्यशः पटहो ढक्का इति, तदनन्तरं किमस्ति? भेर्याम्। एष एव महोदय, एष एव। अन्ते महोदय अत्र पश्यतु महोदय, व्याख्यानेन दत्तं महोदय इदं वाक्यं, मेरी स्त्री दुन्दुभि पुमान्। मेरी स्त्री दुन्दुभि पुमान् इति पठति। एकक्षणम्। अत्र व्याख्या द्रष्टव्या। दुन्दुभि-शब्देन भाति महोदय। अग्रिमं सप्ताहे चर्चां करिष्यामः महोदय। भवतः समयः जातः। एकक्षणं। समय अतीतः। स्वामी तु भेरि स्त्री दुन्दुभिः पुमान् इति पठति। द्वे भेर्याः। इदानीम् एषः स्वामी कः? एषः ग्राह्यः। पश्यन्तु, एकं वदामि। अत्र फुट् नोट् अस्ति मम सविधे। अन्यत् एकं पुस्तकम् अस्ति, द्वे। स्वामी तो अच्छा लौजि मिल गया सम्बन्धः। अत्र पश्यतु, भवान् तत्रैव गच्छतु। इदानीं यत्र पूर्वं व्याख्यानं प्रति गच्छति। एकं क्षणम्। अत्र अस्ति एव। अहं भवतः व्यस्तता नास्ति चेत् अहं क्षणाभ्यन्तरे, यथा मम तर्हि सन्तुष्टिः न भविष्यति यत् समाधानं न जातं। मम पार्श्वे समयः अस्ति महोदय। किमपि नास्ति। अत्र पाठभेदः अस्ति तावदेव। एकक्षणम् अहं वदामि, पश्यतु। मम मनसि भ्रमः अस्ति महोदय। अत्र विशेषविधिः कथं महोदय? सूत्रे विशेषविधिः कथं महोदय? अत्र पश्यतु, व्याख्यानेन तु दत्तं, किन्तु सूत्रे विशेषविधे इति कथं ज्ञायते? तदेव वदन्नस्मि। अत्र एकक्षणं। यदि भवतः सविधे कोशस्य मूलम् अस्ति खलु, हार्ड् बुक् यदि अस्ति, तर्हि तत्र फुट् नोट् मध्ये लिखति। यद् मया अधुना तत्र पाठभेदः दर्शितः खलु, अधुनैव अस्माभिः 176 मध्ये 176 मध्ये अधुना तत्र गत्वा अहं पाठभेदं दर्शितवान् खलु। क्या था वो? एक सेकेण्ड्। प्रथमकाण्डं वर्गः कः अस्ति? स्वर्गवर्गः। एकक्षणं, पुनः तत्र गच्छामि। समाधानम् अत्र पश्यतु। अत्र पश्यतु, स्वामिमते नाम पश्यतु, अमरकोशस्य पाठभेदाः बहवः सन्ति महोदय। अवगच्छति? यः पाठः अत्र दृश्यते खलु, किं भेर्यामानकदुन्दुभि इति एकः पाठः अस्ति, परन्तु क्वचित् अमरकोशपुस्तके भेरी स्त्री दुन्दुभिः पुमान् इति पाठः अपि दृश्यते। अतः एव तत्र भानुजीदीक्षितमहोदयः एतद् वाक्यं स्वीकृत्य उदाहृतवान्। कदाचित् भानुजीदीक्षितमहोदयस्य पुरतः अपि एषः पाठः स्यात्। यदा तु भेर्याम् आनकदुन्दुभिः इति वदामः, तर्हि भेर्याम् इति श्रुत्वा तु भेरीशब्दः स्त्रीलिङ्गे अस्ति इति स्पष्टता भविष्यति। किमर्थं? मत्यां बुद्ध्याम् इतिवत् भेर्यां स्त्रीलिङ्गे एव भवति। रूपभेदेन एषः विषयः स्पष्टः भविष्यति। आनकदुन्दुभिः इति दुन्दुभिः हरि इति शब्दवत् अत्र पुल्लिङ्गतायाः अपि निश्चयः भविष्यति, परन्तु अत्र संशयः अस्ति एकः इतोपि। यतः स्त्रीलिङ्गे अपि दुन्दुभिः इति भवितुमर्हति खलु, मतिः मती इतिवत्। अतः अत्र पाठभेदः अस्ति। एषा पङ्क्तिः यथा अस्ति सा तु अस्ति एव, तत्र प्रकारान्तरेण लिङ्गज्ञानं कर्तव्यं, परन्तु भेरी स्त्री दुन्दुभिः पुमान् इति कश्चन सम्पादकः अस्ति, कश्चन स्वामी प्रसिद्धः अस्ति। सम्यक्? अस्तु महोदय। अतः एवं पाठभेदं स्वीकृत्य अत्र तद्विशेषविधेः क्वचित् एतस्य उदाहरणम् उदाहर्तुं शक्यते महोदय। अस्तु महोदय, अवगतं महोदय। अवगतं चेत् सम्यक्। अग्रिमपाठे पुनः उपस्थापयतु विषये चर्चां कुर्मः। विषये धन्यवादः महोदय। उत्तमम्। अन्येषां कोऽपि प्रश्नः अस्ति?
रजनीशजी भवतां परिचयः, भवान् कुतः भवति, किं करोति, किं पठितवान्? महोदय अहं देहली नगरीं वसामि महोदय। अहं मूलतः विकिरणचिकित्सकः अस्ति महोदय। विकिरणचिकित्सकः अस्मि महोदय। विकिरणचिकित्सकस्य आङ्ग्ले किं वक्तव्यं? रेडियोलजिस्ट् महोदय। रेडियोलजिस्ट् अस्ति भवान्? इत्यादिकं कुर्वन्ति तद्? न, रेडियोथेरपि तु भिन्नं महोदय। अल्ट्रासौण्ड् CT स्केन् इति महोदय। CT स्केन्, अस्तु, उत्तमम् उत्तमं। कुतः भवति महोदय भवान्? देहली नगरी महोदय। ओ, आप तो देहली वाले ही, ठीक है। तर्हि परन्तु तथापि भवान् तथा संस्कृतेन भाषते, आश्चर्यम् अस्माकम्। अस्तु अस्तु, परन्तु भवादृशः अत्र तादृशः बहवः सन्ति, साफ्ट्वेर् इंजिनियर् जनाः, वैद्याः, न ज्ञायते तेषां संस्कृते कीदृशः संस्कृत अनुरागी बहवः सन्ति महोदय। बहवः सन्ति। मम सौभाग्यं भवादृशाः लभ्यमानाः सन्ति। न महोदय, अस्माकम् अपि सौभाग्यं महोदय, भवान् पाठितवन्तः महोदय। धन्योऽस्मि। तर्हि अग्रिमे पाठे इतोपि चर्चां करिष्यामः। अस्तु महोदय, धन्यवादः महोदय।